दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्म्यै नमः ॐ महागौर्यै नमः ॐ चण्डिकाय नमः ॐ सर्वज्ञायै नमः ॐ सर्वलोकेश्यै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमयै नमः ॐ पुण्याय नमः ॐ देवयेनय नमः ॐ अयोनिजाय नमः ॐ भूमिजायै नमः ॐ निर्गुणाय नमः ॐ आदारशक्त्यै नमः ॐ अनीश्वर्यय नमः ॐ निर्गमायै नमः ॐ निराकारायै नमः ॐ सर्वगर्वविमर्दिन्यै नमः ॐ सर्वलोकप्रियायै नमः ॐ वाण्यै नमः ॐ सर्वविद्यादिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः ॐ अनीशायै नमः ॐ विन्ध्यवासिन्यै नमः ॐ तेजोवत्यै नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ देवतायै नमः ॐ वह्निरूपायै नमः ॐ सतेजसे नमः ॐ वर्णरूपिण्यै नमः ॐ गुणाश्रयायै नमः ॐ गुणमद्यायै नमः ॐ गुण गुणत्रयविवर्जितायै नमः ॐ कर्मज्ञानप्रदायै नमः ॐ कान्ताय नमः ॐ सर्वसंहारकारिण्यै नमः ॐ धर्मजा धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्षे नमः ॐ कामसंहारि संहते नमः ओम कामक्रोध विवर्जिताय नमः ओम शांकर्ते नमः ओम शांव्य नमः ओम चंद्र सूर्य अग्नि चंद्रसूरियालोचनाय नमः ओम सुजयाय नमः ओम जय नमः ओम जह जहनाव्ये नमः ओम जनपूजितायै नमः ॐ शास्त्रायै नमः ॐ शास्त्रमय नमः ॐ नित्यायै नमः ॐ शुभायै नमः ॐ चन्द्रार्धमस्तकायै नमः ॐ भारत्यै नमः ॐ ब्राह्मर्त्ये नमः ॐ कल्पायै नमः ॐ कर्लाय नमः ॐ कृष्णपिङ्गलाय नमः ॐ ्रह्म्ये नमः ॐ नारायणे नमः ॐ रौद्रे नमः ॐ चन्द्रमृतपरिष्कृताय नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ महामायायै नमः ॐ जगस्तृष्ट्यकारिण्यै नमः ॐ ब्रह्माण्डकोटिसंस्थानायै नमः ॐ कामिन्यै नमः ॐ कमलालयायै नमः ॐ का कात्यायन्यै नमः ॐ कलातीताय नमः ॐ कालसंहारकारिण्यै नमः ॐ योगनिष्ठायै नमः ॐ योगी गम गम्याय नमः ॐ योगिध्येयायै नमः ॐ तपस्विन्यै नमः ॐ ज्ञानरूपायै नमः ॐ निराकारायै नमः ॐ भक्तभीष्टप्रफलप्रदायै नमः ॐ भूतात्मिकायै नमः ॐ भूतमात्रे नमः ॐ भूतेश्यै नमः ॐ भूतधारिण्यै नमः ॐ स्वारी मध्यागताय नमः ओं शाड़ाधारा दिवर्धन्ये नमः ओं मोहिताय नमः ओम अंशुभा नमः नम शुभ शुभाय नमः ओं सूक्षमाय नमः ओम मात्राय नमः ॐ निरालसायै नमः ॐ निमज्ञाय नमः ॐ नीलशङ्कषाय नमः ॐ नित्यायै नमः ॐ नन्दिन्यै नमः ॐ हरायै नमः ॐ परायै नमः ॐ सर्वज्ञानप्रदायै नमः ॐ अनन्ताय नमः ॐ सत्यायै नमः ॐ दुर्लभरु दुर्लभरूभरूपिण्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदाय नमः